एतत् सर्वमपि अतिरिच्य आविश्य प्रविश्य विभक्ति धारयति सर्वतः अव्ययः ईश्वरः। ईश्वरः इत्युक्ते यः ईशनशीलः व्यापकशीलः ईश्वरः। भागवते नीलचक्रवर्ती नारायणस्य तत्त्वं पृच्छति, नारायणस्य तत्त्वं मां बोधयतु इति। नारायणः कुत्रापि आकाशे उपविशति इति सः न उक्तवान्। सः उक्तवान् स्थित्युद्भव प्रलयहेतुरहेतुरस्य यत् स्वप्नजागरसुषुप्तिषु सत् बहिश्च। स्थिति उद्भव प्रलयस्य हेतुः यः, यः अहेतुः यस्य कारणं कोऽपि नास्ति, यः स्वप्नजागरसुषुप्तिषु सत् वस्तु अस्ति, बहिः अन्तः प्रकाशमानं वस्तु अस्ति, सञ्जीवितानि तदवे नरेन्द्र। नीचक्रवर्ति समीपं वदति एतदेव नारायणस्य स्वरूपम्। यत् अत्र सशस्त्र व्याप्तमस्ति, ईश्वरयुक्त कुत्रापि उपविश्य जड्जिमेण्ट् डे मध्ये आगच्छति किमपि न वदति। ईश्वरः अत्र अस्ति, इदानीम् अस्ति, वयमेव अत्रैव, ईश्वर एव अस्ति। इदानीं